हरि ओम श्रीकृष्णाय नमः। श्रीपरमगुरुवे नमः। श्रीभगवानुवाच कर्मणा देवनेत्रेण जन्तुर्देहोपपत्तये स्त्रिया प्रविष्टम् उदरं पुंसो रेतः कणाश्रयः कललं त्वेकरात्रेण पञ्चरात्रेण बुद्बुदं दशाहेनो तु करकन्धूपेशयण्डं वा ततः परं मासेन तु शिरोद्वाभ्यां भावन्ध्राङ्गविग्रह नखलोमास्ति चरमाणि लिङ्गछिद्रो भवस्त्रिभिः चतुर्भिर्धातवः सप्त पञ्चभिः क्षुद्रडिङ्भवः षड्भिर्जरायुणवीता कुक्षौ भ्राम्यति दक्षिणे मातुर्जग्धान्नपानाद्यैर्दध्यातुर्सम्पते शेते विणमूत्रयोर्गर्ते सायं तुर्जन्तु सम्भवे कृमिभिः सर्वांग सौकुमार्यात् प्रतिक्षणं मूर्छामाप्नोयरुत्क्लेशस्ततस्तत्रैच्छुतितैर्मुहुः कटुतीक्ष्णोष्णलवणारुक्षाम्लादिभिरुल्बणैः मातृभुक्तैरुपस्पृष्टा सर्वाङ्गो स्थितवेदनः उर्वेण संवृतस्तस्मिन् अन्त्रस्तैस्य बहिरावृतः आस्ते कृत्वा शिराकुक्षौ भुग्नपृष्ठशिरोधरा अकल्पास्वाङ्गचेष्टायां शकुन्तैव पञ्जरे तत्र तल्लब्धस्मृतिर्दैवात् कर्मजन्म सतोद्भवं स्मरन् दीर्घमनुच्छ्वासं शर्म किं नाम विन्दते आरभ्य सप्तमान् मासान् लब्धो बोधोऽपि वेपितः नैकत्रास्ते सूतिवातैर्विष्टा भूरिव सोदरः नाथमान ऋषिर्भीता सप्तवधिकृताञ्जलिः स्तुवीति तं विक्लवया वाचा यो नोदरेऽर्पितः जन्तुर्वाच तस्योपसन्नमवितुं जगदीक्षयात् नानातनोर्भुवि चलच्चरणारविन्दं सोऽहं व्रजामि शरणं ह्यकुतो भयं मे येनेदृशी गतिर्दर्शसतोऽनुरूपा यस्त्वत्र बद्ध इव कर्मभिराभृतात्मा भूतेन्द्रिया स्वयमवीमवलम्ब्य मायाम् आस्ते विशुद्धमविकारमखण्डबोध मातप्यमान हृदये वसतिं नमामि या पञ्चभूतरचिते रहितः शरीरे छन्नो यथेन्द्रियगुणार्थजिदात्मकोऽहं तेनाभिकुण्ठमहिमानमृषिं तमेनं वन्दे परं प्रकृतपुरुषयो पुमांसं यनमाययोर्गुणकर्मनिबन्धनेऽस्मिन् संसारिके पतिचरस्तदविश्रमेण नष्टस्मृतिः पुनरयं प्रवृणीतलोकं युक्त्वा कया महदनुग्रहमन्तरेण ज्ञानं यदेतददधात् कतमा सदेवः त्रैकालिकं स्थिरचरेष्वनुवर्तितांसा तं जीवकर्मपदवीमनुवर्तमाना स्थापत्रयोपशमनाय वयं भजेम देहन्यदेहविवरे जठराग्निना श्रीबिणमोत्रकूपपतितो भृशतप्तदेहा इच्छन्नितो विवसितुं गणयन् स्वमासान् निर्वास्यते कृपणधीर्भगवन् कदा नु येनेदृशी गतिसमौ दशमास्यै स सङ्ग्राहितः पुरुदयेन भवादृशेन स्वेनैव तुष्यति कृतेन स दीननाथ को नाम तत्प्रतिविनाञ्जलिमस्य कुर्यात् पश्यत्ययं धिषणया ननु सप्तवग्नि शारीरिके दशशरीर्यपरास्वदेहे यदशिष्टया समतमहं पुरुषं पुराणं पश्येर्बहिर्हृदि चैत्यमिव प्रतीपं सोऽहं वसन्नपि विभो बहुदुःखवासं गर्भान्ननिर्जिगमिषे बहिरन्धकूपे यत्रोपया तमुपसर्पति देवमाया मिथ्यामतिर्यदनुसंसृतिचक्रमेतद् तस्मादहं विगतविक्लव उद्भिरिष्य आत्मानमासु तमसा सुहृदात्मनैव भूयो यथा विसनमेतदनेकरन्ध्रं मायो भविष्यदुपासादितविष्णुपादः कपिलुवाच एवं कृतमतिर्गर्भे दस्मास्य स्तुवन्निषि सद्यः क्षिपन्त्यवाचीनं प्रसूत्यै सूतिमारुतः तेनावसृष्टा सहसा कृत्वा वाक्शिर आतुरः विनिष्क्रामति कृच्छेण निरुक्ष्वासो हतस्मृति
पतितो भुव्यशृङ्मोत्रे विष्टा भूरि विचेष्टते रोरुयति गते ज्ञाने विपरीतां गतिं गता परच्छन्दं न विदुषा पुष्यमाणो जनेन सा अनभिप्रेतमापन्नः प्रत्याख्यातुमनीश्वरः सायितो शुचिरपर्यङ्के जन्तु स्वेदजदूषिते नेषा कण्डूयनेङ्गानाम सनोत्थानचेष्टने तुदन्त्यामत्वचं दंसामस्कामद्गुणादयः रुदन्तं विगतज्ञानं कृमया कृमिकं यत्तथा इत्येवं शैशवं भुक्त्वा दुःखं पौगण्डमेव च अलब्धाभीप्सितो ज्ञानादि वध्यमन्यु सुचार्पितः सदेहेन मानेन वर्धमानेन मन्युना करोति विग्रहं कामी कामिष्वन्ताय चात्मनः भूतैः पञ्चभिराराब्धे देहे देहबुधोस्कृत अहममेत्य सद्वाह करोति कुमतिर्मतिं तदर्थं कुरुते कर्म यद्वध्यो याति संसृतिं योनुवाति ददत्क्लेशम् अविद्याकर्मबन्धना यद्यसद्भिः पथि पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुस्तमो विशति पूर्वत सत्यं शौचं दया मौनं बुद्धिः श्रीर्हिर्यशः क्षमा समोदमो भगश्चेति यदसङ्घाद्यादिसत्ययं त्वेष्वान्तेषु मूढेषु खण्डितात्मस्वसाधुषु सङ्गं न कुर्याच्छो यच्छेषु योषिति क्रीडा मृगेषु च न तथा स्या भवेन्मोहो बध्यश्चान्यप्रसङ्गतः योषितसङ्गाद्यथा पुंसो तथा तत्सङ्गिसङ्गतः प्रजापतिः स्वां दुहितरं दृष्ट्वा तद्रूपदर्शितः रोहिद्भूतां सवन्वादवद्वृक्षरूपी हतत्रपः तत्सृष्टसृष्टेषु को न खण्डितधीपुमान् ऋषिं नारायणमृते योऽसिन्मय्येह मायया बलं मे पश्य मायाया स्त्रीमय्या जैनो दिशां यः करोति पदाक्रान्तान् भ्रूवृजिम्भेण केवलं सङ्गं न कुर्यात् प्रमदासु जातु योगस्य पारं परमारुरुक्षु मत्सेवया प्रतिलब्धात्मलाभो वदन्ति या निर्यदवारमस्य योपयाति शनैर्माया योऽसिद्देव विनिर्मिता तामीक्षेतात्मनो मृत्यो तृणैकूपमिवावृतं या मन्यते पतिं मोहान् मनमाया मृषभा इति स्त्रीत्वं स्त्रीसङ्गतः प्राप्तो मिथ्यापत्यगृहप्रदं तामात्मनो विजानीयात् पत्यपत्यगृहात्मकं दैयोपसादितं मृत्युं मृगयोर्गायनं यथा देहेन जीवभूतेन लोकाल्लोकमनुव्रजन् भुञ्जान एव कर्माणि करोत्यविरितं पुनः जिहो यस्यानुगो देहो भूतेन्द्रियमनोमया तन्निरोधस्य मरणमाविर्भावस्तु सम्भवः द्रव्योपलब्धिस्थानस्य द्रव्येच्छायोग्यता यदा तत्त्वपञ्चत्वमहं मानादुत्पत्तिर्द्रव्यदर्शनं यथा क्षणो द्रव्यवयव दर्शनायोग्यता यदा तदैव चक्षुषो द्रष्टुर्दृष्ट्वातियोग्यतानयोः तस्मान्नकार्यः सन्त्रास्तो न कापरण्यं न सम्भ्रमः बुद्ध्वा जीवगतिं धीरो मुक्तसङ्घश्चरेद्यः सम्यक् दर्शना बुद्ध्या योगवैराग्ययुक्तया मायाविरजिते लोके चरेण्यस्य कलेवरं श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलेयोपाख्याने जीवगतिर्नामैकत्रिंशः श्रीगोविन्दार्पणमस्तु।